ॐ शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ॐ सरल संस्कृतगीताश्रवणाय सर्वेषां स्वागतम्। गतकक्षायां वयं षोडशाध्यायस्य अन्तिमश्लोकान् पठितवन्तः। षोडशाध्यायस्य अन्तिमश्लोकान् पठित्वा एवमेव अध्यायस्य सङ्ग्रह सारसङ्ग्रहः इति न, अध्यायस्य सारमपि दृष्टवन्तः। षोडशाध्याये किमुक्तम् अत्र दैवी सम्पत् आसुरी सम्पत् इति सम्पद्वयम् उक्तम्। दैवी सम्पत् सम्पादनीय, आसुरी सम्पत् वर्जनीय इत्येवं। सम्पत् इत्युक्ते अस्माकं स्वभावे एव वर्तते। सम्पत् इति अस्माभिः नूतनतया सम्पादितं नास्ति। पूर्वजन्मसु अनेकानि कर्माणि कृतानि खलु। तेषां फलरूपेण कश्चित् स्वभावः वर्तते। तेन स्वभावेन सह वयं सर्वे उत्पन्नाः। सः स्वभावः एव तत्र दैवी सम्पत् वा आसुरी सम्पत् वा भवति। दैवी सम्पत् यदि न्यूनं वर्तते चेत् दैवी सम्पत् ततोपि साधनीया भवति। आसुरी सम्पत् भवति चेत् तत् वर्जनीया, सा सम्पत् वर्जनीया भवति इत्येवम् अस्माभिः दृष्टमासीत्। इदानीं अत्र सप्तदशाध्यायः इदानीम् अस्माभिः पठनीयः। सप्तदशाध्यायस्य नाम श्रद्धात्रयविभागयोगः इति। श्रद्धात्रयविभागयोगः इति। श्रद्धा श्रद्धा इति वर्तते खलु। श्रद्धा इति तस्य अर्थः कः इति जानीमः अनन्तरमेव। परन्तु श्रद्धा इति कथं निर्णीयते इत्युक्ते कश्चित् वयमपि पश्यामः। प्रथमं पूर्वाध्यायेपि वयं दृष्टवन्तः। आसुरी सम्पदा युक्ताः जनाः अपि यज्ञान् कुर्वन्ति। आसुरी सम्पदा युक्ताः जनाः अपि यज्ञान् कुर्वन्ति खलु। दम्भो दर्पः अभिमानश्च इत्यादि इत्यादि बुद्ध्या दम्भः वर्तते, दर्पः वर्तते, अभिमानः वर्तते। यक्ष्ये दास्यामि मोदिष्ये इत्येवं वदन्तः यज्ञान् कुर्वन्ति। परन्तु ते फलं प्राप्नुवन्ति वा? तेषां श्रद्धा वर्तते वा इति तत्र द्रष्टव्यः। पूर्वाध्याये अन्यः एकः विषयः उक्तः। किं पूर्वाध्याये त्रयोविंशतितमश्लोके त्रयोविंशतितमश्लोके किमुक्तं? यः शास्त्रविधिमुत्सृज्य वर्तते कामकारतः इति उक्तम्। शास्त्रविधिम् उत्सृज्य इत्युक्ते उत्क्षिप्य, त्यक्त्वा, अश्रद्धया परित्यज्य। अश्रद्धया शास्त्रं किम्, अहं शास्त्रं न अङ्गीकरोमि इत्येवं शास्त्रविधिम् उत्सृज्य वर्तते कामकारतः यथेच्छं प्रवर्तते। न स सिद्धिमवाप्नोति, सः सिद्धिं न प्राप्नोति इति अत्र उक्तमासीत्। शास्त्रविधिः इत्युक्ते वेदे यदुक्तं तत् तत्तु त्यक्त्वा श्रद्धया परित्यज्य। इदानीमपि अत्र अस्मिन् अध्याये श्रद्धा इति वर्तते खलु। अत्रापि प्रथमः प्रश्नः एवमेव वर्तते। अर्जुनस्य प्रश्नः, ये शास्त्रविधिमुत्सृज्य इति अर्जुनस्य प्रश्नः अपि वर्तते अस्मिन् अध्याये अपि। शास्त्रविधिम् उत्सृज्य श्रद्धया अन्विताः इति अर्जुनस्य प्रश्नः वर्तते। अनन्तरं श्रीकृष्णः किं वदति? त्रिविधा श्रद्धा भवति इति श्रीकृष्णः वदति। अत एव अस्य अध्यायस्य नाम श्रद्धात्रयविभागयोगः इति। त्रिविधा श्रद्धा। आसुरी सम्पद् वर्तते, दैवी सम्पद् वर्तते। दैवी सम्पद् इत्युक्ते सात्विकी सम्पत् अथवा न दैवी सम्पत् या वर्तते, दैवी सम्पद् या वर्तते सा सम्पत् सत्त्वगुणप्रधाना वर्तते। दैवी सम्पत् या वर्तते सा सम्पत् सत्त्वगुणप्रधाना वर्तते। आसुरी सम्पत् इति पूर्वं पठितमासीत्। आसुरी सम्पत् यत् वर्तते सा सम्पत् रजोगुण तमोगुण प्रधान। रजोगुणः तमोगुणः अपि द्वावपि अत्यन्तं सन्निकृष्टौ इत्युक्ते क्लोस्, अत्यन्तं सन्निहितौ अथवा सन्निकृष्टौ। दैवी सम्पत् केवलं
सत्वगुण युक्ता एवमस्ति। पूर्वस्मिन् अध्याये या दैवी सम्पत् इति उक्ता सा एव इदानीं सात्विकी श्रद्धा इति उच्यते। दैवी सम्पत् एव सात्विकी श्रद्धा। सात्विकी श्रद्धा अस्मात् इत्युक्ते श्रद्धा इति स्त्रीलिङ्गशब्दः खलु, अत एव सात्विकी श्रद्धा, राजसी श्रद्धा, तामसी श्रद्धा इति। व्यस्त व्यस्तपदे भवतः चेत् व्यस्तपदः पदे इत्युक्ते टु डिफरेंट वर्ड्स। सात्विकी श्रद्धा शब्दद्वयं वर्तते। सात्विकश्रद्धा इति वदामः चेत् समासः भवति। सात्विकश्रद्धा, राजसश्रद्धा, तामसश्रद्धा इति वदामः चेत् समासः भवति। सात्विकी श्रद्धा इति वदामः चेत् पदद्वयं तत्र वर्तते, सात्विकी श्रद्धा इति। किमपि वा भवतु, अत्र श्रद्धात्रयं वर्तते इति वयम् अस्मिन् अध्याये वयं पठामः। पूर्वस्मिन् अध्याये या आसुरी या दैवी सम्पत् आसीत् सा सम्पदेव इदानीं सात्विकी श्रद्धा। पूर्वस्मिन् अध्याये या आसुरी सम्पत् इति उक्ता सा आसुरी सम्पत् एव अस्मिन् अध्याये राजसी श्रद्धा, तामसी श्रद्धा इति सूक्ष्मरूपेण अस्माभिः अवगन्तव्यम्। इदानीं श्रद्धा शब्दस्य अर्थः कः इति ज्ञातव्यः खलु। श्रद्धा श्रद्धा इत्युक्ते शङ्कराचार्याणां निर्वचनं वर्तते, गुरु वेदान्तशास्त्रेषु विश्वासः श्रद्धा इति वाक्यं वर्तते। गुरु वेदान्तवाक्येषु विश्वासः श्रद्धा अर्थात गुरूणां वचनानि, वेदान्तशास्त्रस्य वचनानि, तेषु विश्वासः। विश्वासः इति शब्दस्यापि कः अर्थः स्वीकरणीयः? विश्वासः इत्युक्ते ब्लैण्ड् फेत् इति न, ब्लैण्ड् फेत् इति वा बिलीफ् इति वा न स्वीकरणीयः। फेत् तत्र श्रद्धा इति शब्दस्य फेत् इत्यपि आङ्ग्लभाषायां कदाचित् ट्रान्स्लेशन् कुर्वन्ति, परन्तु तत् समीचीनं न भवति। श्रद्धा शब्दस्य फेत् इति न स्वीकरणीयं, फेत् अथवा बिलीफ् इति न स्वीकरणीयं। कस्मात् कारणात् इत्युक्ते तत् ब्लैण्ड् बिलीफ् अपि भविष्यति। यथा कश्चित् वदति, तत्र कश्चित् लोकः वर्तते, तत्र त्वं गमिष्यसि इति वा किमपि वा वदन्ति, तत्र ब्लैण्ड् बिलीफ् एव वर्तते। परन्तु अत्र शास्त्रविषये अस्मिन् शास्त्रे किं कीदृशी श्रद्धा इत्युक्ते गुरोः वचने विश्वासः इत्युक्ते यदि अहम् अस्मिन् मार्गे गच्छामि चेत् अवश्यं फलं प्राप्स्यामि इति ट्रस्ट् इति वक्तुं शक्नुमः। अर्नेस्नेस् इति आङ्ग्लभाषायां ट्रस्ट् इति एवमेव अर्नेस्नेस् इति वक्तुं शक्नुमः। कस्मात् कारणात् इत्युक्ते संस्कृतभाषायां केचन शब्दाः सन्ति, एवं सन्ति, तेषाम् आङ्ग्लभाषायाम् अनुवादः कर्तुं न शक्यते। उदाहरणतया धर्मः इति पदं स्वीकरोतु। धर्मः इति धर्म इति शब्दस्य किं वक्तुं शक्नुमः? अनेके शब्दाः तत्र आगच्छन्ति। आङ्ग्लभाषायाम् अनेकानां शब्दानां समूहः संस्कृतभाषायां धर्मः इति शब्दस्य अर्थः भवति। एवमेव श्रद्धा इति शब्दस्यापि, श्रद्धा इत्युक्ते केवलं फेत् इति वदामः चेत् समीचीनं न भवति। केवलं ट्रस्ट् इत्यपि न वक्तुं शक्नुमः। ट्रस्ट्, अर्नेस्नेस् इत्येवं द्वित्राणि पदानि समाहृत्य वक्तुं शक्नुमः। किमपि वा भवतु, गुरुः एवं गच्छति, एवं वदति, अस्मिन् मार्गे गच्छ इति वदति। अहम् अस्मिन् मार्गे गच्छामि चेत् अवश्यं फलं प्राप्स्यामि। अद्य उदाहरणानि अपि शास्त्रे वयं पश्यामः। नद्याः तीरे फलानि सन्ति इति। नद्याः तीरे फलानि सन्ति। यदि भवान् नदीं तीर्त्वा गच्छति चेत् तत्र आम्रफलानि वा किमपि फलानि तत्र भवन्ति, फलानि प्राप्स्यसि त्वम् इति। श्रद्धया गन्तव्यमिति चेत् नदी तरणीया भवति। नदीं तीर्त्वा अन्यत् पारं गत्वा तत्र यदि वयं पश्यामः चेत् तत्र आम्रवृक्षाः सन्ति, आम्रफलानि च सन्ति इत्येवं सा श्रद्धा। अर्थात् गुरोः वचनानुसारम् अनुष्ठानेन, वचनानुसारेण अनुष्ठानेन फलं प्राप्स्यति। अहं फलं प्राप्स्यामि इति श्रद्धा इति विश्वासः, श्रद्धा इति। गुरुवेदान्तवाक्येषु विश्वासः श्रद्धा इति। वेद अध्यात्मशास्त्रे अथवा अध्यात्मशास्त्रे अध्यात्ममार्गे इति वा, अध्यात्ममार्गे ये जनाः तिष्ठन्ति, अर्थात् साधकाः इति वदामः खलु, साधकाः ये भवन्ति,
तेषां श्रद्धा अत्यन्तम् आवश्यकी भवति। यदि श्रद्धा नास्ति चेत् पूर्वाध्याये यथा अस्माभिः दृष्टं यक्ष्ये दास्यामि मोदिष्ये इति यज्ञो दानं तपश्चैव इति, तत्र यज्ञः दानं तपः इत्यादीनि कर्माणि सन्ति खलु। आसुरी सम्पदा युक्ताः जनाः अपि यज्ञान् कुर्वन्ति। आसुरी सम्पदा युक्ताः रावणासुरः रावणः अथवा कः इन्द्रजित् इत्यादि जनाः अपि यज्ञान् कुर्वन्ति। परन्तु तेषां श्रद्धा कीदृशी अस्ति इत्युक्ते तामसी श्रद्धा एव। एवम् अत्र द्रष्टव्यः। अतः श्रद्धा इति अध्यात्ममार्गे अत्यन्तम् आवश्यकं वर्तते। न तु तामसी श्रद्धा, न तु राजसी श्रद्धा, अपि तु सात्विकी श्रद्धा अवश्य अनुष्ठातव्या भवति इति अस्माभिः ज्ञातं। श्रद्धा एव श्रद्धा वित्तो भूत्वा इत्यपि एकं वाक्यं वर्तते। बृहदारण्यकोपनिषदि एकं वाक्यं वर्तते। यदि त्वम् अध्यात्ममार्गे अग्रे गन्तुम् इच्छसि तदानीं श्रद्धा वित्तो भूत्वा अग्रे गच्छतु इति। श्रद्धा वित्तः इत्युक्ते श्रद्धा एव वित्तं यस्य सः। वित्तम् इत्युक्ते धनं। यदि अहं कुत्रचित् गन्तुमिच्छामि चेत् उदाहरणतया हैदराबादतः देहलीं प्रति गन्तुमिच्छामि। देहलीं प्रति गन्तुमिच्छामि चेत् मम समीपे धनम् आवश्यकं भवति। धनम् एव वित्तं। वित्तम् इत्युक्ते धनम्। अत्र केश् रूपेण वा किमपि अन्यस्मिन् रूपेण स्वीकृत्य गमिष्यामि। यदि अमेरिका गन्तव्यं चेत् डालर्स् अपेक्षितानि भवन्ति। तदेव वित्तं तत्र। एवम् अत्र अस्मिन् मार्गे किं वित्तम् इत्युक्ते श्रद्धा एव वित्तं। श्रद्धा एव वित्तं यस्य सः स श्रद्धावित्तः इति। त्वं श्रद्धावित्तो भूत्वा अथवा मनुष्यः श्रद्धावित्तो भूत्वा आत्मन्येव आत्मानं पश्यति इति तत्र तत्र वाक्यं वर्तते प्रथमपुरुषे। किं श्रद्धावित्तो भूत्वा आत्मन्येव, तत्पूर्वमपि ततः प्रागपि एकं वर्तते। शान्तो दान्तः उपरतः तितिक्षुः। शान्तः अर्थात् शमगुणसम्पन्नः। शान्तः दान्तः दम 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 दमः दमेन युक्तः दान्तः, शमेन युक्तः शान्तः इति। शान्तो दान्तः उपरतः अर्थात् उपरति इति गुणः वर्तते खलु, तया युक्तः उपरतः इति। शान्तो दान्तः उपरतः तितिक्षुः। तितिक्षा यस्य वर्तते सः तितिक्षुः इति। उपरतः तितिक्षुः। श्रद्धावित्तो भूत्वा, श्रद्धा इति वित्तं स्वीकृत्य अर्थात् मनसि श्रद्धा भवतु इति। आत्मा आत्मन्यात्मानं पश्येत्। आत्मनि एव, आत्मनि इत्युक्ते अन्तःकरणे एव आत्मानं परमात्मानं अहं ब्रह्मास्मि इति ज्ञानं प्राप्स्यति इति अत्र प्राप्नोति इति अत्र वाक्यं वर्तते। एवम् अध्यात्ममार्गे गन्तुं श्रद्धा एव वित्तम् इति उपनिषदः वदन्ति। श्रद्धावित्तः इत्यपि बृहदारण्यकोपनिषदि वयं पश्यामः। एवं श्रद्धा अत्यन्तम् आवश्यकं भवति। अत्र अध्यात्ममार्गे के कानि सोपानानि। प्रप्रथमं सोपानं कर्मयोगः इति। कर्मयोगः इत्युक्ते अत्र यज्ञः दानं तपः इत्यादीनि करणीयानि खलु। यज्ञः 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 इत्युक्ते किं? समष्टिक्षेमाय यद्यद्वयं कुर्मः तत्सर्वमपि यज्ञः एव। यज्ञशब्दस्य विस्तरेण निर्वचनं दत्तं खलु श्रीकृष्णेन। न तु केवलं तत्र ऋत्विजः भवन्ति, यजमानः भवति, अग्नौ आहुतिः ददति इति न। यज्ञः इत्युक्ते समष्टिक्षेमाय यद्यत् क्रियते तत्सर्वमपि यज्ञः इति श्रीकृष्णेन उक्तं खलु। द्रव्ययज्ञाः, तपोयज्ञाः, ध्यानयज्ञाः इत्येवं स्वाध्यायध्यानयज्ञाश्च इत्येवं श्रीकृष्णेन उक्तं खलु। अनेकानि कर्माणि यज्ञ इति यज्ञरूपेण स्वीकरणीयानि। एवं यज्ञः। तपः इत्युक्ते किम्? आत्मनः शुद्ध्यर्थम्, आत्मनः अर्थात् अन्तःकरणस्य शुद्ध्यर्थं यानि कर्माणि वयं कुर्मः तानि कर्माणि सर्वाण्यपि तपः इति उच्यन्ते। अत्र अस्मिन् अध्याये अपि तपः नाम कीदृशः इति तत्र विस्तरेण विचारणा वर्तते। एवम् अत्र वयं पश्यामः, अस्मिन् अध्याये पश्यामः। अत्र विषयः किम्? अत्र
किम् अध्यायस्य निर्माणं कीदृशं वर्तते इति वयं पश्यामः चेत् त्रिषु श्लोकेषु प्रथमश्लोके अर्जुनस्य प्रश्नः वर्तते। प्रथमश्लोके अस्य अयम् अध्यायः अर्जुनस्य प्रश्नेन सह आरभ्यते। अत्र अर्जुनस्य प्रश्नः प्रथमं भवति। प्रश्नस्य समाधानरूपेण शेषः अध्यायः भवति। एवम् अर्जुनस्य प्रश्नः श्रीकृष्णेन संक्षेपेण समाधानं वर्तते प्रथमम्। अनन्तरं सात्विकी श्रद्धा कीदृशी, राजसी श्रद्धा कीदृशी, तामसी श्रद्धा कीदृशी इति त्रिषु श्लोकेषु अथवा चतुर्षु श्लोकेषु चतुर्षु श्लोकेषु अनन्तरं श्रद्धा कथं वर्तते, त्रिविधा श्रद्धा कथं वर्तते इति श्रीकृष्णः वदति। अनन्तरं त्रिभिः श्लोकैः अर्थात् अष्टमश्लोकादारभ्य दशमश्लोकपर्यन्तम् अष्टमश्लोकादारभ्य दशमश्लोकपर्यन्तम् आहारविषये सात्विक आहारः कीदृशः अथवा सात्विकी प्रवृत्त्या युक्ताः सात्विक्या प्रवृत्त्या युक्ताः जनाः कीदृशम् आहारं स्वीकुर्वन्ति। एवमेव राजस्य श्रद्धया अन्विताः श्रद्धया अथवा प्रकृत्या अन्विताः ते कीदृशाः आहारं स्वीकुर्वन्ति। एवमेव तामस श्रद्धया युक्ताः कीदृशम् आहारं स्वीकुर्वन्ति इति। एवमेव यज्ञविषये यज्ञविषये सात्विकी श्रद्धा कीदृशी भवति, राजसी श्रद्धा कीदृशी भवति, तामसी श्रद्धा कीदृशी भवति इति त्रयः श्लोकाः। पुनः त्रयः न षट् श्लोकाः तपसः विषये एव भवन्ति। तपसः विषये चतुर्दशश्लोकादारभ्य एकोनविंशतितमश्लोकपर्यन्तं फ्रम् 14 to 19 चतुर्दशश्लोकादारभ्य एकोनविंशतितमश्लोकपर्यन्तं षट् श्लोकाः तपसः विषये एव भवन्ति। अनन्तरं त्रयः श्लोकाः दानविषये सन्ति। अनन्तरम् अध्यायसमाप्तिपर्यन्तम् ॐ तत् सत् इति त्रयः शब्दाः सन्ति खलु। त्रयः शब्दाः तेषां प्राधान्यं किम्, ॐ तत्सत् इति वदामः। सर्वदा अध्यायस्य अथवा कक्षायाः समापनसमये अपि ॐ तत्सत् इति वदामः खलु। एवमेव भगवद्गीतायाम् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु इति वदामः। यदा यदा ग्रन्थस्य समाप्तिः भवति तदापि ॐ तत्सदिति लिखन्ति। ॐ शब्दस्य तत् इति शब्दस्य सत् इति शब्दस्य किं तत्र कः अर्थः, किं प्रामाण्यं तत्र श्रीकृष्णः विस्तरेण वदति। एवम् अस्य अध्यायस्य निर्माणं वर्तते। अत्र अध्याये किम् आश्वासनम् अथवा सन्देशः कः इत्युक्ते प्रकृतिम् आश्रित्य अथवा सात्विकीं श्रद्धाम् आश्रित्य कर्माणि करोतु। यदि कर्माणि करोति चेत् सफलानि भवन्ति कर्माणि। यदि राजसीं प्रकृतिम् आश्रित्य अथवा राजसीं श्रद्धाम् आश्रित्य अथवा तामसीं श्रद्धाम् आश्रित्य कर्माणि करोति चेत् फलं भवति एव, परन्तु पुरुषार्थं न सिद्ध्यति। पुरुषार्थः न सिद्ध्यति। एवं पुरुषार्थः इत्युक्ते मोक्षः। मोक्षपुरुषार्थमार्गे त्वं न गच्छसि, अन्यस्मिन् मार्गे गच्छसि इत्येवम् अत्र विषयः। अयम् अध्यायः अपि आत्मनः परिशीलनार्थमेव। पूर्वाध्यायः अपि आत्मनः परिशीलनार्थम् अर्थात् अन्तःकरणस्य शुद्ध्यर्थम् आत्मनः परिशीलनार्थमेव खलु दैवी सम्पद् आसुरी सम्पद् इति। अयम् अध्यायः अपि एवमेव वर्तते, आत्मनः परिशीलनार्थम्। एवमेव अन्यः अपि विषयः वर्तते। अत्र ये जनाः शास्त्रं न जानन्ति तेषां का गतिः इति श्रीकृष्ण अर्जुनस्य प्रश्नः वर्तते। इदानीं प्रथमं श्लोकं पठामः चेत् अवगतं भवति। श्रीनिवास प्रथमं श्लोकं पठतु। अर्जुन उवाच अथ श्रद्धात्रयविभागयोगो नाम सप्तदशोऽध्यायः। अर्जुन उवाच ये शास्त्रविधिमुत्सृज्य यजन्ते श्रद्धयान्विताः तेषां निष्ठा तु का कृष्ण सात्वमाहो रजस्तमः। सत्त्वमाहो रजस्तमः। ओके, उत्तमम्। ये जनाः शास्त्रविधिम् उत्सृज्य, शास्त्रविधि इति एक एव शब्दः, शास्त्रविधिम् उत्सृज्य यजन्ते श्रद्धया अन्विताः तेषां निष्ठा तु का
कृष्ण सत्वम् अहो रजः तमः इत्येवम्। अत्र अर्जुनस्य प्रश्नः कीदृशः? पूर्वाध्याये ये यशास्त्रविधिमुत्सृज्य वर्तते कामकारतः इति श्रीकृष्णेन उक्तं खलु। अर्जुनस्य मनसि शङ्का उत्पद्यते। सर्वे जनाः शास्त्रं न जानन्ति। लोके अनेके जनाः इदानीन्तनाः अत्यन्तं बहुलाः सन्ति। पूर्वस्मिन् काले अपि अर्जुनस्य काले अपि बहवः जनाः आसन् इति गम्यते। कस्मात् कारणात् इत्युक्ते शास्त्रं केचन अनेके जनाः न जानन्ति इति। पूर्वस्मिन् काले द्विजाः इत्युक्ते ब्राह्मणक्षत्रियवैश्याः त्रयः अपि द्विजाः इति परिगणिताः खलु। द्विजानाम् एव वेदाध्ययने अधिकारः आसीत्। द्विजानाम् अर्थात् ब्राह्मण क्षत्रिय वैश्य इति त्रयः वर्णाः सन्ति खलु। त्रयाणां वर्णानां जनाः ये भवन्ति तेषां वेदेषु शास्त्रे वेदाध्ययने अधिकारः आसीत्। ते एव यज्ञादीनि कर्माणि कुर्वन्ति स्म। अन्येषां जनानां का स्थितिः? अन्ये जनाः शास्त्रविधिं न जानन्ति। यज्ञे एवं करणीयं। यज्ञः इत्युक्ते शास्त्रविधिः वर्तते खलु। शास्त्रविधिः इत्युक्ते वयमपि यदि वयं सर्वे जनाः वयं यज्ञान् न कुर्मः, परन्तु कदा कदा श्राद्धयज्ञः भवति। श्राद्धकर्म अपि यज्ञ एव। तदानीं दर्भाः एवं स्थापनीयाः अस्मिन् दिशि अथवा अस्मिन् न अस्यां दिशि स्थापनीयाः, एवं स्थापनीयाः, एवं जलं प्रोक्षणीयम्, एवमेव करणीयम् इति तत्र इति कर्तव्यता इत्युक्ते स्टेप् बै स्टेप् किं करणीयम् एतस्य अनन्तरम् एवं किं करणीयम् इति भवति खलु। बहवः जनाः न जानन्ति, वयमपि न जानीमः। यदा पुरोहितः वदति यथा पुरोहितः वदति तथा अपि तथैव वयमपि कुर्मः। एवं शास्त्रविधिं ये जनाः अजानन्तः, अत्र ये शास्त्रविधिम् उत्सृज्य पूर्वाध्याये उत्सृज्य इत्युक्ते तत्र अश्रद्धया अनादृत्य इत्युक्ते अनादरेण ऐ डोण्ट् केर्, अनादरः इत्युक्ते ऐ डोण्ट् केर् इति पूर्वाध्याये ऐ डोण्ट् केर् इति। अस्मिन् अध्याये ऐ डोण्ट् केर् इति न, अहं न जानामि, शास्त्रं न पठितवान् अस्मि, संस्कृताध्ययनाय समयः नासीत्, अन्यशास्त्रेषु एव अस्माकम् अध्ययनं जातं, मैथमेटिक्स् मध्ये वा अन्यस्मिन् शास्त्रे वा किमपि अन्यस्मिन् शास्त्रे मम अध्ययनं जातम्, अतः शास्त्रं न जानामि, परन्तु श्रद्धा वर्तते, किमपि करणीयमस्ति। केचन जनाः अन्य देशान्तरं गच्छन्ति। देशान्तरम् इत्युक्ते अमेरिकायां वा ब्रिटन् मध्ये वा अन्यत्र कुत्र वा गच्छन्ति। तत्र गमनानन्तरं तेषां मनसि श्रद्धा उत्पद्यते। अरे अस्माभिः ज्ञातव्यं खलु, अस्माकं सम्प्रदायः कीदृशः, अस्माकं संस्कृतिः कीदृशी इति ज्ञातव्या खलु इति तेषां मनसि श्रद्धा जायते। श्रद्धायाः कारणेन ते कर्माणि कर्तुम् आरभन्ते। तस्मिन् समये तेषां मनसि चिन्तनं वर्तते, अहं किमपि न जानामि, अहं कर्म कर्तुं कथं शक्नोमि, कर्माणि सम्पूर्णतया त्यजामि एव इति बुद्धिः। एवं बुद्धिः मास्तु। श्रद्धया कर्माणि करोति चेत् तव पुरुषार्थसाधकं भवति इति अत्र श्रीकृष्णः आश्वासनं ददाति। यद्यपि त्वं शास्त्रं न जानासि, यद्यपि शास्त्रज्ञानं नास्ति तव, तथापि कर्माणि कर्तुं शक्नोषि। कर्माणि श्रद्धया कर्माणि कृत्वा सम्यक् ज्ञानं प्राप्तुं शक्नोषि इति अस्माकं ग्रन्थेषु अनेकानि उदाहरणानि सन्ति खलु। उदाहरणतया रामायणे शबरी वर्तते। शबरी तत्र मुनीनां परिचर्यां करोति स्म। सा तदेव न मुनीनां वचनानि श्रवणं कृत्वा तपः अपि आचरति स्म। शबरी न केवलं परिचारिका, न केवलं परिचर्या, अपि तु श्रवणमपि अकरोत् सा। अत एव आचार्यप्रसादलब्धज्ञाना इति तस्याः वर्णनमस्ति। अत्र रामायणव्याख्यायां, रामायणस्य व्याख्या वर्तते खलु, गोविन्दराजीयव्याख्या इत्यस्यां व्याख्यायां गोविन्दराजः लिखति गुरु किं तत्र आचार्यप्रसादलब्ध ब्रह्मज्ञान इति गोविन्दराजाचार्याः लिखन्ति।
एवमेव अस्माकं काळहस्ती इत्यादि क्षेत्रेषु तत्रापि काचित् कथा वर्तते। कन्नप्प इति कश्चित् भक्तः आसीत्। सोऽपि शास्त्रं न अधीतवान्। शास्त्रं न अधीतवान्, परन्तु श्रद्धया तत्र कृतवान्, पूजां कृतवान्। अनेन कारणेन सोऽपि मुक्तिं प्राप्तवान्। एवमेव शबरी अपि ब्रह्मज्ञानं प्राप्य सा अपि ज्ञानी अथवा ब्रह्मज्ञान आसीत्। एवमेव श्रद्धा अनेकाः कथाः अस्माकं ग्रन्थेषु लभ्यन्ते अथवा दृश्यन्ते। एवम् अत्र श्रीकृष्णः आश्वासनं ददाति। आश्वासनम् इत्युक्ते अश्यूरेन्स्। चिन्ता मास्तु, यदि त्वं शास्त्रं न जानाति भवान् चेत् तथापि चिन्ता मास्तु इति आश्वासनं ददाति। He gives an assurance। आधुनिकानां प्रश्नानां समाधानम् अत्र वर्तते। आधुनिकाः जनाः अपि एवं वदन्ति खलु, वयं संस्कृतज्ञाः न, संस्कृतं न जानीमः, शास्त्रं न जानीमः, किं करणीयमिति। अतः अस्माकं सर्वेषाम् आश्वासनरूपेण श्रीकृष्णस्य वचनानि सन्ति अस्मिन् अध्याये। तत्र शास्त्रविधिम् उत्सृज्य इति शब्दस्य शङ्कराचार्याः शास्त्रविधिम् अपश्यन्तः इति लिखन्ति। शङ्कराचार्याणां भाष्यं पश्यामः चेत् ये केचित् शास्त्रविधिं शास्त्रविधानं श्रुति शास्त्र चोदनां, श्रुतिः किं वदति, स्मृतिः किं वदति इति चोदना इत्युक्ते एवं कुरु एवं मा कुरु इति चोदना इत्युक्ते। चोदनम् उत्सृज्य परित्यज्य यजन्ते देवादीन् पूजयन्ति श्रद्धया अन्विताः इति लिखन्ति शङ्कराचार्याः। अत्र तेषां व्याख्याने किं वर्तते, शास्त्रविधिम् अपश्यन्तः, शास्त्रविधिं न जानन्तः इत्येवं, शास्त्रविधिं न जानन्तः इत्येव ते लिखन्ति। मधुसूदनसरस्वत्याः व्याख्यायां शास्त्रविधिम् अनादृत्य इति लिखन्ति। अनादृत्य इत्युक्ते अनादरणेन इति। परन्तु तदपेक्षया शङ्कराचार्याणां भाष्यमेव समीचीनमिति मन्ये। तत्र मधुसूदनाचार्याः किं लिखन्ति इत्युक्ते, शास्त्रविधिम् अनादृत्य इति। यज्ञः करणीयः, किं अत्र पठिष्यामि। शास्त्रविधिं ज्ञात्वापि अश्रद्धया तमुत्सृज्य इति मधुसूदनसरस्वती लिखन्ति। परन्तु ज्ञात्वापि अश्रद्धया इति युक्तं न इति अहं चिन्तयामि। यथा शङ्कराचार्यैः लिखितं शास्त्रविधानम् उत्सृज्य परित्यज्य यजन्ते देवादीन् श्रद्धया अन्विताः पूजयन्ति। अत्र शङ्कराचार्याः पुनः लिखन्ति, श्रुतिलक्षणं वा कञ्चित् शास्त्रविधिम् अपश्यन्तः। शास्त्रविधिम् अपश्यन्तः इत्युक्ते अजानन्तः एव वृद्धव्यवहारदर्शनादेव। वृद्धव्यवहारः इत्युक्ते मम पिता एवं कृतवान्, मम पितामहः एवं कृतवान् इति वृद्धव्यवहारदर्शनं। मम अग्रजाः एवं कृतवन्तः इत्येवं, मम पूर्वजाः एवं कृतवन्तः इति वृद्धव्यवहारदर्शनेन वृद्धाः एवम् अकुर्वन् अहमपि तत् अनुसरामि इत्येवम्। एवमेव आनन्दगिरिव्याख्यायामपि एवमेव वर्तते। नीलकण्ठव्याख्यायामपि एवमेव वर्तते। ये शास्त्रविधिं श्रुति सदाचार कुलाचाराः गृह्यन्ते इति नीलकण्ठव्याख्यायां ते लिखन्ति। श्रुति सदाचार कुलाचाराः इति। कुलाचाराः अपि भवन्ति। अस्माकं कुले एवम् आचारः वर्तते, अहम् एवम् अनुतिष्ठामि इत्येवं। शास्त्रविधिमुत्सृज्य नीलकण्ठव्याख्यायां कुलाचारशब्दस्य अन्यः अपि व्याख्या वर्तते। कुलाचार यजन्ते, यजन्ते इत्युक्ते पूजयन्ति तातकूपादीन् इत्युक्ते मम पिता, अयं कूपः मम पित्रा निर्मितः, खनितः। अयं कूपः, देयर इज अ वेल, कूपः इत्युक्ते वेल, मम पित्रा खनितः, मै फादर गाट इट डग इति। तत्र तस्य जलमेव गङ्गाजलतुल्यम् इति अहं श्रद्धया पूजां करोमि इति। तातकूपादीन् मत्पित्रा कृतः अयं कूपः, मत्पित्रा कूपः कृतः अयं कूपः, गङ्गाशतादपि अधिकः अत्रैव फलमिति। शतादपि अत्रैव अधिकः, अत्रैव फलम् इति सः चिन्तयति, श्रद्धया करोति।
मम पिता इदम् अत्र देवालयं निर्मितवान् इति वा कूपं तत्र कृतवान् इति वा अत्रैव अहं करिष्यामि इति श्रद्धया करोति इति तत्रापि श्रीकृष्णः अङ्गीकरोति सा श्रद्धा अपि अङ्गीकार्या एव इति सा श्रद्धा अपि अङ्गीकार्या यजन्ते श्रद्धयान्विताः श्रद्धया इति शब्दस्य आस्तिक्यबुद्ध्या श्रद्धा इत्युक्ते आस्तिक्यबुद्धिः अपि आस्तिक्यबुद्धिः इत्युक्ते अस्ति इति बुद्धिः आस्तिक्यबुद्धिः मम गुरुः एवम् उक्तवान् अत्र नद्याः तीरे फलानि सन्ति अत्र अहं गमिष्यामि अस्ति अस्ति इति बुद्धिः आस्तिक्यबुद्धिः आस्तिक्यबुद्ध्या अन्विताः अन्विताः इत्युक्ते आस्तिक्यबुद्ध्या युक्ताः तेषां निष्ठा निष्ठा इत्युक्ते तेषां स्थितिः तेषां निष्ठा तु का कृष्ण निष्ठा इत्युक्ते निश्चयेन अवस्थानम् इति खलु निष्ठा स्था धातुः निष्ठा इत्युक्ते निश्चयेन अवस्थानं तेषां स्थितिः तेषां गतिः इति वा तेषां गतिः का कृष्ण ते असुरेषु अन्तर्भवन्ति वा ते देवेषु अन्तर्भवन्ति वा इति तेषां श्रद्धा दैवी श्रद्धा वा आसुरी श्रद्धा वा इति प्रश्नः अत्र अनेके जनाः शास्त्रं न जानन्ति आधुनिक यथा आधुनिकाः आधुनिकानां सर्वेषामपि अयमेव प्रश्नः तेषां का गतिः तेषां निष्ठा कीदृशी सत्वम् अहो रजस्तमः इति सत्वम् इत्युक्ते सात्विकी निष्ठा वा अत अहो अहो इत्युक्ते अहोस्वित् इति कस्य शब्दः वर्तते खलु संस्कृतभाषायाम् अहो इत्युक्ते अथवा इति अहोस्वित् इति अहोस्वित् इत्युक्ते अथवा सात्विकी श्रद्धा वा अथवा अन्या श्रद्धा वा इति सात्विकी भवति वा अथवा आसुरी भवति वा सत्वम् आहो रजस्तमः रजः इत्युक्ते राजसी निष्ठा भवति वा अथवा तामसी निष्ठा भवति वा निष्ठा भवति वा इति अर्जुनस्य प्रश्नः श्रद्धा इति अत्यन्तम् अपेक्षितः अपेक्षिता श्रद्धा अत्यन्तम् अपेक्षिता अस्ति अस्मिन् मार्गे वयं यदि भागवतं पश्यामः चेत् भागवते चतुर्थाध्याये न अध्यायेन चतुर्थस्कन्धे प्रथमाध्याये धर्मस्य धर्मः इति वर्तते खलु धर्मः इति तत्र पुरुषरूपेण वर्णितः अस्ति देवः धर्मः इति देवः इति धर्मः इति धर्मशब्दस्य कदाचित् धर्मशब्देन वयं कदाचित् यमः यमः इति अपि स्वीकुर्मः केषुचित् ग्रन्थेषु धर्मः इत्युक्ते यमधर्मराजः इत्यपि वदामः खलु यमः वा अन्यः वा धर्मः इति वर्तते धर्मस्य पत्न्यः बह्व्यः सन्ति धर्मस्य पत्न्यः अर्थात् वैव्स् काः ताः ताः इत्युक्ते इत्युक्ते धर्मस्य पत्न्यः श्रद्धा मैत्री दया शान्तिः इति बह्व्यः पत्न्यः सन्ति धर्मस्य श्रद्धया सह तत्र श्रद्धायाः अपत्यं कः इत्युक्ते श्रद्धायाः अपत्यं शुभः इति धर्ममार्गे यः कश्चित् अनुसरति श्रद्धया अनुसरति चेत् शुभं भवति इति अर्थः यदि धर्ममार्गं श्रद्धया अनुसरति चेत् शुभं भवति इति वक्तुं धर्मः इति पुंलिङ्गशब्दः श्रद्धा इति स्त्रीलिङ्गशब्दः तयोः पुत्रः कः इत्युक्ते शुभः इति शुभम् इति संस्कृतभाषायां वदामः शुभः इति पुंलिङ्गरूपेण तत्र उक्तमासीत् एवमेव मैत्री इति काचित् भार्या वर्तते मैत्र्याः अपत्यं कः इत्युक्ते प्रसादः इति धर्ममार्गे वर्तते मैत्रीं वहति सर्वैः सह मैत्रीं वहति चेत् तस्य फलरूपं किं भवति फलरूपेण प्रसादः भवति प्रसादः इत्युक्ते चित्तप्रसादः टेन्शन् न भवति इति सर्वैः सह मित्रतया वर्तते चेत् मनसि टेन्शन् किमपि न भवति इति स एव मनसः प्रसादः इति धर्मस्य भार्याः काः काः एवमेव तासां पुत्राः का इत्यपि धर्मस्य कुटुम्बस्य वर्णनं तत्र प्रथमाध्याये चतुर्थस्कन्धे श्रीमद्भागवते वयं पश्यामः तदपि अस्माभिः द्रष्टव्यं भवति द्वितीयं श्लोकं पठतु श्रीनिवास तथैवाचार्य त्रिविधा भवति श्रीभगवानुवाच त्रिविधा भवति श्रद्धा देहिनां सा स्वभावजा
सात्विकी राजसी चैव तामसी चेति तां शृणु। उत्तमम्। त्रिविधा भवति श्रद्धा देहिनां सा स्वभावजा। स्वभावजा सात्विकी राजसी च एव तामसी च इति तां शृणु इति। त्रिविधा त्रिविधा इत्युक्ते त्रिप्रकारः भवति। वयं इदानीं जानीमः त्रिविधा भवति इति। कस्मात् कारणात् इत्युक्ते त्रयः गुणाः सन्ति खलु। त्रयाणां गुणानाम् अनुसारेण तिस्रः श्रद्धाः इति, अथवा त्रिविधा श्रद्धा अस्ति इति। त्रिविधा श्रद्धा अथवा तिस्रः श्रद्धाः इति वा। अस्माकं गुणानाम् अनुसारेण त्रिविधा भवति श्रद्धा देहिनां। देहिनाम् इति शब्दस्य देहाभिमानवताम् इति लिखन्ति शङ्कराचार्याः। देहाभिमानवताम् अत्र स्थूलशरीरः सूक्ष्मदेहः इति वर्तते खलु। सूक्ष्मदेहे अथवा लिङ्गशरीरे एव, अथवा सूक्ष्मशरीरः अथवा लिङ्गशरीरः इति वदामः खलु, तत्रैव खलु श्रद्धा इत्यादीनि सर्वाणि भवन्ति। प्रथमं श्रद्धा तत्रैव वर्तते, अनन्तरं स्थूलदेहे आगच्छति। मम मनसि श्रद्धा वर्तते चेत् मम देह स्थूलदेहे अपि श्रद्धा आगमिष्यति। एवं देहिनाम् अहम् एवं देहादि सङ्घातवान् इति, शरीरेन्द्रिय सङ्घातवान् अहम् इति भावना येषां जनानां वर्तते, ते सर्वे अपि देहिनः इति। देहिनां सा सा इत्युक्ते श्रद्धा स्वभावजा। स्वभावजा इति शब्दस्य शङ्कराचार्याः लिखन्ति जन्मान्तरकृतः। जन्मान्तरकृतः इत्युक्ते पूर्वस्मिन् जन्म, पूर्वस्मिन् इति न, पूर्वेषु अनेकानि जन्मानि सन्ति खलु। पूर्वजन्मसु इति स्वीकरणीयं। पूर्वजन्मसु अनेकेषु जन्मसु इति, न केवलम् एकस्मिन् जन्मनि इति। जन्मान्तरकृतः धर्मादिसंस्कारः। अनेकानि कर्माणि कृतानि पूर्वजन्मसु। तेषु कर्मसु केचन धर्मकर्म, कानिचन धर्मकर्माणि अपि सन्ति। धर्म आदि अर्थात धर्म अधर्म अपि स्वीकरणीयः। धर्मादि इत्युक्ते धर्मसंस्काराः भवन्ति, अधर्मसंस्काराः अपि भवन्ति। पुण्यकर्माणि कृतानि तेषां संस्काराः भवन्ति, पापकर्माणि कृतानि तेषां संस्काराः अपि भवन्ति। अत एव मनुष्यः यदा जायते तस्य केचन शुभसंस्काराः सन्ति, केचन इति न, संस्कारः पुंलिङ्गशब्दः एव। केचन शुभसंस्काराः सन्ति, केचन अशुभसंस्काराः इत्यपि सन्ति। उत्तमाः वासनाः अथवा अधमाः वासनाः, ताभिः सर्वाभिः वासनाभिः युक्ताः एव वयं जाताः इति। स्वभावजः स्वभावजः जन्मान्तरकृतम् इदानीम् उत्पन्न, इदानीम् अभिव्यक्तः। जन्मान्तरकृतः धर्मादिसंस्कारः इदानीम् अभिव्यक्तः। अत्र मरणकाले अभिव्यक्तः स्वभाव उच्यते इति ते लिखन्ति। मरणकाले अभिव्यक्तः, मरणकाले स्वभावः अभिव्यक्तः भवति। जन्मान्तरे अनन्तरं तदेव भवति। ते एव संस्काराः उत्पद्यन्ते। एवं सा स्वभावजा। की की कीदृशी सा इत्युक्ते सात्विकी श्रद्धा, राजसी श्रद्धा, तामसी श्रद्धा इति तां शृणु इति। अतः श्रद्धा श्रद्धा प्लस सत्वं भवति चेत् श्रद्धा सात्विकी श्रद्धा। सात्विक्या श्रद्धया कीदृशाः जनाः उत्पद्यन्ते? सात्विकी श्रद्धा वर्तते, अर्थात श्रद्धा वर्तते, सत्वगुणः वर्तते। सत्वगुणः सत्व श्रद्धा वर्तते। तदानीं जनाः कीदृशाः जनाः भवन्ति? उदाहरणतया मुनयः, ऋषयः इत्यादि जनाः, अथवा लोकहितैषिणः ये जनाः भवन्ति, ते सर्वे अपि सात्विक्या श्रद्धया उत्पद्यन्ते। यदि राजसी श्रद्धा भवति चेत्, राजसी श्रद्धा भवति चेत् कीदृशाः जनाः आगच्छन्ति? पॉलिटिशियन्स् आगच्छन्ति, पॉलिटिकल लीडर्स्, राजानः, अधिकारिणः, मन्त्रिणः इति वा, नेतारः, योद्धारः, अथवा वणिजः। वाणिज्यं धन सम्पादनमपि रजोगुणस्य स्वभावः एव खलु, धनसम्पादनमपि। एवमेव तेषां रजोगुण वा राजसी श्रद्धा भवति चेत् एवं प्रकाराः जनाः उत्पद्यन्ते। तामसी श्रद्धा भवति चेत् कीदृशाः जनाः? तामसी श्रद्धा भवति चेत् हिंसा स्वभावः, स्वभाविनः, हिंसा तत्पराः इति वदामः, हिंसा तत्पराः, अथवा
टीवी अडिक्ट्स् इत्यादि जनाः अपि टीवी द्रष्टुं शक्नुवन्ति। अन्ये जनाः यत् वदन्ति ते कुर्वन्ति। अन्ये जनाः एवं करोतु, एवं शिरच्छेदं करोतु इति वदन्ति चेत् गत्वा कुर्वन्ति। मूढाः जनाः भवन्ति इति। मूढाः जनाः किं हिंसा प्रकृतयः एवं तामसी श्रद्धया तामस्या श्रद्धया युक्ताः जनाः एवं भवन्ति इति अत्र विषयः। एवं त्रिविधा भवति श्रद्धा। एवं सत्त्वा एवं श्रद्धा भवति चेत् अस्माकं प्रवर्तनं कथं भवति, भिन्नविषयेषु श्रद्धा कीदृशी वर्तते इति अग्रिमश्लोकेषु वयं द्रक्ष्यामः। एतावत् अत्र स्थापयामः इति मन्ये, समयः जातः। प्रश्नः वर्तते वा? धन्यवादः आचार्य। प्रश्नः नास्ति वा आचार्य? तर्हि स्थापयामः। हरिः ओम् तत्सत्।